अथ श्री सदाशिवध्यानम्। डिं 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 कदडिम्बडिम्बडमरूपाणौ सदाय शवये पुं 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 कदसर्पजालहृदयं गङ्गं च घण्टारवम् वं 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 कदवं वहनं कारुण्यपुण्यात्परम् भं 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 कदभं नयनं ध्यायेत् शिवं शङ्करम् यावत् तोयधराधराधर धराधाराधरा भूधरा यावत् चारु सुचारु चारु चमरं चामीकरं चामरम् यावत् रावण राम राम रमणं रामायणे श्रूयताम् तावत् भोग विभोग भोगमतुलं योगायते नित्यशः। यस्याग्रे द्राट द्राट टुट टुट ममलं टन् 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 तैलं तैलं तु तैलं कुकुकुकुकुं सङ्घङ्क घङ्क सङ्घङ्कम् डंसं डंसं डुडंसं डुहि डुहि चकितं भूपकं भूयनालम् ध्यायस्ते विप्रगाहे सवलति सवसः पातु वः चन्द्रचूड गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितम् खट्वाङ्ग च सितं सितः च वृषभः कर्णे सिते कुण्डले गङ्गाफने सिता जटा पशुपचे चन्द्रराशितो मूर्धनि सोमं सर्वसितो ददातु विभवं पापक्षयं सर्वदा।